देवो भानुशशीधरा तुतो मतो गुरुभार्गवसूर्यनन्दनः राहुश्च केतुश्च परं नवग्रहाः कुर्वन्तु मः पूर्णमनोरथं सदा उपेन्द्रम् इन्द्रो वरुणो हुताशनस्त्री विक्रमो भानुशकश्चतुर्भुजः गन्धर्वयक्षोरगसिद्धिचरणाः कुर्वन्तु मः पूर्णमनोरथं सदा नलोदवीचिसगरः पुरोरभात् शाकुन्तलेयो भरतो धनञ्जयः रामत्रेयं वेद्यबलीयं युधिष्ठिरः कुर्वन्तु मः पूर्णमनोरथं सदा मनोर्मरीचे प्रभुदक्षान्नारदः पराशरो व्यासवसिष्ठभार्गवः पारीके कुम्भोद्भवगर्गोत्तमः कुर्वन्तु मः पूर्णमनोरथं सदा ब्रह्मा सची सत्यपति च देवकी गौरी च लक्ष्मी च द्विजयी च रुक्मणी कुर्मो गजेन्द्रः सचराचराधरा कुर्वन्तु मः पूर्णमनोरथं सदा गंगा च क्षिप्रा यमुना सरस्वती गोदावरी वेत्रवती च सदा नर्मदा सा चन्द्रभागा वरुणोत्वसी नदी कुर्वन्तु मः पूर्णमनोरथं सदा तुङ्गप्रभातो गुरुचक्रपुष्करं गया विमुक्ता बदरी वटेश्वरः केदार पंपा सरसश्च निविशं कुर्वन्तु मः पूर्णमनोरथं सदा शङ्खश्च दुर्वासितपत्रचामरं मणिः प्रदीपो वररत्नकाञ्चनम् सम्पूर्णकुम्भः सौतो हुताशनः कुर्वन्तु मः पूर्णमनोरथं सदा प्रयाणकाले यदीवातु मङ्गले प्रभातकाले च निभाविषेश्चने धर्मार्थकामाय जयाय वासितं व्यासेन गुरुर्यातु मनोरथं हि तथा इति कृतो श्री मङ्गलस्तोत्रं सम्पूर्ण